श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं विंशाधिकशततमः सर्गः प्रतिप्रयाते काकुत्स्थे महेन्द्रः पाकशासनः अब्रवीत् परमप्रीतो राघवं प्राञ्जलिं स्थितम् अमोघं दर्शनं राम तवास्माकं नरशभ प्रीतियुक्तास्मतेन त्वं ब्रूहि यन्मनसोत् यन्मनसेप्सितम् एवमुक्तो महेन्द्रेण प्रसन्नेन महात्मना सुप्रसन्नमना हृष्टो वचनं प्राह राघवः यदि प्रीतिसमुत्पन्ना मयि ते विबुधेश्वर वक्ष्यामि कुरु मे सत्यं वचनं वदतां वर मम हेतोः पराक्रान्ता ये गता यमसाधनं ते सर्वे जीवितं प्राप्य समुत्तिष्ठन्तु वानराः मत्कृते विप्रयुक्ता ये पुत्रैर्दारैश्च वानराः तान् प्रीतमनसः सर्वान् द्रष्टुमिच्छामि मानद विक्रान्ताश्चापि शूराश्च न मृत्युं गणयन्ति च कृतयत्ना विपन्नाश्च जीवयै तान् पुरन्दर मत्प्रियेष्वभिरक्ताश्च न मृत्युं गणयन्ति ये त्वत्प्रसादात् समेत्युस्ते वरमेतमहं वृणे नीरुजे निर्व्रणांश्चैव सम्पन्नबलयौरुषान् गोलाङ्गूलांस्ततर् तदर्क्षाश्च द्रष्टुमिच्छामि मानद अकाले चापि पुष्पाणि मूलानि च फलानि च नद्यश्च विमलास्तत्र तिष्ठेयुर्यत्र वानराः श्रुत्वा तु वचनं तस्य राघवस्य महात्मनः महेन्द्रः प्रत्युवाचेदं वचनं प्रीतिसंयुतं महानयं वरस्यात् यस्त्वयोक्ता रघुतम द्विर्मया नोक्त पूर्वं च तस्मादेतद् भविष्यति समुत्तिष्ठन्तु ते सर्वे हताये युधि राक्षसैः वृक्षाश्च सह गोपुच्छैर्निकृता न बाहवः नीरुजो निर्व्रणाश्चैव सम्पन्नबलपौरुषा समुत्थास्यन्ति हरय सुप्तादि निद्राक्षये यथा सुहृद्भिर्बान्धवैश्चैव ज्ञातिभिस्वजनेन च सर्व एव समेष्यन्ति संयुक्ताः परया मुदा अकाले पुष्पशव शबलाः फलवन्तश्च पादपाः भविष्यन्ति महेश्वास नद्यश्च सलिलायुताः सव्रणैः प्रथमं गात्रैर् इदानीं निर्व्रणैः समैः ततः समुत्थिता सर्वे सुत्वेव हरिसत्तमाः सुप्त्वेव हरिसप्तमाः बभूवुर्वानरा सर्वे किं त्वेदतीति विस्मिताः काकुत्स्थं परिपूर्णार्थं दृष्ट्वा सर्वे सुरोतमाः अब्रुवन् परमप्रीता स्तुत्वा रामं स लक्ष्मणं गच्छायोध्यामीति मितो राजन् विसर्जय च वानरान् मैथिलीं सान्त्वयस्वान् वैनाम् अनुरक्तां यशस्विनीं भ्रातरं भरतं पश्य त्वच्छोकात् व्रतचारिणं शत्रुघ्नं च महात्मानं मातृः सर्वा परन्तप अभिषेचय चात्मानं पौरान् गत्वा प्रहर्षय एवमुक्त्वा सहस्राक्षो रामं सौमित्रिणं वर सह विमानैः सूर्य सङ्काशैर्ययौ हृष्टः सुरैः सह अभिवाद्य च काकुत्स्थः सर्वांस्तान् त्रिदशोत्तमान् लक्ष्मणेन सह भ्रात्रा वासमायाज्ञपयत्तथा तदा
ततस्तु सा लक्ष्मण राम पालिता महाचमूर्हृष्टजना यशस्विनी श्रिया ज्वलन्ती वीरराज सर्वतो निशा प्रणीते वही शीतरश्मिना। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे विंशत्यधिकशततमः सर्गः।